ॐ विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिर्वोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। सद्गुरुभ्यो नमो नमः। दिल्ली विश्वविद्यालयेन सर्वभाषा समित्या च सम्भूय आयोज्यमानायाम् अस्याम् एकदिवसीयायाम् सरलमानकसंस्कृतम् इति विषयिण्यां कार्यशालायाम् अत्र भवतां सर्वेषां स्वागतम्। भवद्भ्यः सर्वेभ्यः सविनयं प्रणम्य स्वीय अनुभवान् स्वीय विचारांच अत्र संविभाजयामि। अस्य द्वितीय सत्रस्य अध्यक्षाः आचार्य भारतेन्दु पांडे महोदयाः, प्रथम पंक्ति स्थिताः विद्वद्वरेण्याः, दिल्ली विश्वविद्यालयस्य संस्कृत विभागाध्यक्ष आचार्याः ओमनाथ बिमली महोदयाः, अस्माकं सर्व मित्रवर्याः आचार्याः प्रमोद शर्मा महोदयाः, सत्यपाल सिंह महोदयाः, अत्र धनंजय महोदयाः, रणजित महोदया तु पलायिताः एवं यतो हि आरंभे रणजित महोदयेन मम पक्षतः बहुविधं कार्यं कृतं यदा ते एनसीईआरटी मध्ये आसन् तदा। रणजित महोदयः तत्र केकेश मिश्र महोदयः आसन् अध्यक्षा एनसीईआरटी इत्यत्र, राष्ट्रीय शैक्षिक अनुसंधान प्रशिक्षण परिषद एनसीईआरटी पुस्तक निर्माणार्थम् एवमेवमं साधु उक्तं साधु उक्तं भवद्भिः। अत एव रणछोड़ः कृष्णस्य नाम रणछोड़ः इति युक्तियुक्तः साधु। तैः तस्मिन् काले मन्ये विंशति पञ्चविंशति वर्षेभ्यः प्राक् मम ध्वनिना काश्चन बालकथाः यूट्यूब मध्ये स्थापिता, एनिमेशन स्टोरीज इन संस्कृत इति, एवम् एवं रणजित महोदयेन। अतएव भवन्तः जानन्ति वर्षमिदं पञ्चाशत्तमं वर्षं, मया पूर्वमपि उक्तं निवेदितम् आसीत् तदा, आकाशवाणीतः संस्कृतवार्तानां प्रसारणस्य इदं वर्षं पञ्चाशत्तमं, गोल्डन इयर, सुवर्णजयन्ति वर्षम्। यतोहि चतुःसप्तत्युत्तर ऊनविंशशततमे वर्षे 1972 जून मासे त्रिंशत्तमे दिनांके आकाशवाणीतः संस्कृतवार्ता प्रसारणम् आरब्धमासीत् इति भवन्तः जानन्ति। मया एतदर्थं विषयोऽयम् अत्र सन्दर्भ्यते यतोहि आरम्भे कियत् काठिन्यम् अस्माभिः अनुभूतं, नूनं काठिन्यं सर्, दिल्ली विश्वविद्यालये हिंदू महाविद्यालये मया प्रवेशः अनन्तरं लब्धः। पूर्वं मम नियुक्ति आकाशवाण्यां सञ्जाता आसीत्, अनन्तरं मया अत्र एम् ए शास्त्रीपरीक्षाम् उत्तीर्य काशीतः अहम् अत्र आगतवान् इति। तदा एतत् सौविध्यं नासीत्, टेक्निकल् इन्फार्मेशन् टेक्नोलजि इति, सूचनाप्रविधि तादृशः प्ररूढः प्रौढः नासीत् इति कृत्वा अस्माभिः प्रत्येकमपि आङ्ग्लशब्दस्य वा हिन्दीशब्दस्य अनुवादः संस्कृतभाषया केन प्रकारेण करणीयः इति अस्माकं कृते समाह्वानम् आसीत्, चेलेञ्ज् चुनौति समाह्वानम् आसीत्। साम्प्रतं यथा आचार्य प्रमोद महोदयः जानाति, सी एस् टी टी
कमीशन फॉर टेक्निकल एंड साइंटिफिक टर्मिनोलॉजी CSTT भवन्ति तत्र शब्द निर्माणं भवति ग्लॉसरी शब्दावली निर्माणं भवति एषा प्रक्रिया तदा अस्माभिः आरब्धा यत् केन प्रकारेण लोकभोग्यं संस्कृतं स्यात् कृषकः अपि अवगन्तुं शक्नोति यथा भवद्भिः उक्तं तत्र भवतां जन्मभूमौ ग्रामे कश्चन जनः सः अपि कथयति इयम् आकाशवाणी सम्प्रति वार्ता श्रूयन्ताम् इति अतएव ताः वार्ताः श्रुत्वा जनाः एवम् अनुभवेयुः यत् अस्माभिरपि संस्कृतम् अवगन्तुं शक्यते इति यतो हि भाषायाः यावान् समधिकः प्रयोगः भवति भाषणे लेखने श्रवणे पठने यत्किमपि तदा भाषा जीविता यथा आचार्येण रत्नमोहन झा महोदयेन उक्तम् पूर्वम् अत्र भवत्या महाभागया अपि उक्तं बिम्लीमहोदयेन अपि उक्तं यतो हि पुस्तकस्था तु या विद्या धन्यवादः रणजित् महोदय भवन्तः स्मृता मया यत् ते ऋणं त्यक्त्वा गता इति यतो हि अधिकाधिकः प्रयोगः भवेत् इति काठिन्यं नास्ति तत्र आरम्भे काठिन्यं भवति यतोहि अहं कथयामि अनन्तरं तु वार्तानुवादः सरलः सञ्जातः वार्ताप्रसारणमपि सरलं सञ्जातं साम्प्रतं यदि कश्चन कथयति भवान् क्रिकेट् क्रीडायाः सततविवरणं लैव् टेग् कामेण्ट्रि कथयतु अहं वक्तुं शक्नोमि यतोहि अभ्यासः सञ्जातः इति कृत्वा केवलम् अभ्यासः एव अपेक्षते भाषणे लेखने पठने श्रवणे यत्किमपि स्यात् अतएव अहम् अत्र सरलमानकसंस्कृतमिति विषयः विस्तरेण विशदरीत्या झा महोदयेन अत्र भवतां सम्मुखम् उपस्थापितः परम् अहं कथयामि यत् अनुभूतं मया मीडिया पर्सन् इति वक्तुं शक्यते जनसञ्चार कर्मकरमाध्यमेन मया यत् किमपि अनुभूतं तत्रास्ति भाषा इति उच्यते संस्कृतं केवलं भाषा नास्ति अहं सविश्वासं सगौरवं दृढतया वक्तुं शक्नोमि संस्कृतं केवलं भाषा नास्ति एतदस्ति ध्वनिविज्ञानं ध्वनिविज्ञानं द सैन्स् आफ् साउण्ड् यथा महाभागेपि अत्र AI इति कृत्रिमप्रज्ञायाः सन्दर्भः प्रदत्तः कृत्रिमप्रज्ञाविशिष्टाः जनाः टेक्नोक्रेट् जनाः साउण्ड् टेक्नोक्रेट् जनाः ते तु संस्कृतव्याकरणम् आश्रित्य पाणिनीयव्याकरणम् आश्रित्य अनेकधा शोधकार्यं कुर्वन्ति तत्र अनेकविधं साहाय्यम् अवाप्नुवन्ति इति प्राकृतं स्यात् अपभ्रंशभाषाः वा स्युः तत् विषयः भिन्नः परं प्रयोगे संस्कृतं नास्ति इति तु वयं सर्वे इति ऐतिह्यं जानीमः इतिहासः केन प्रकारेण ब्रिटेन देशीयैः जनैः आङ्ग्लैः अत्र षड्यन्त्ररूपेण अस्माकं यद् गौरवम् इण्डियन् नालेज् सिस्टम् इति यद् उच्यते ज्ञानपरम्पराः ता दूषिताः प्रक्षिप्ताः अनेकविधम् इण्टर्पोलेशन् प्रक्षेपणं कृतमस्ति सः विषयः अपि विद्वद्भिः विचार्यते परिशील्यते अत एव अहं कथयामि मकारत्रयमस्ति आङ्ग्लभाषायां मैथमेटिक्स म्यूजिक मीटर मैथमेटिक्स इति पांडे महोदयः गणितं म्यूजिक इति संगीतं मीटर इति छन्दशास्त्रं यथा गणितविषये अनुशासनम् अस्ति नियमानां कठोरता अस्ति यथा संगीते संगीत इति शास्त्रीयगायने शास्त्रीयसंगीते नियमनम् अनुशासनम् अस्ति यथा मीटर छंद शास्त्रे तत्र अनुशासनम् अस्ति तद्वत् संस्कृत ध्वनि विज्ञाने अपि नियमनम् अनुशासनम् अस्ति अतएव एषा देववाणी दिव्यवाणी अमरवाणी इति विशेषणैः विद्वद्भिः उपबृंहिता अस्ति अतएव यथा कदाचित् अहम् एतदपि कथयामि भारतस्य विषये केचन पृच्छन्ति भारतविषये भवन्तः किं जानन्ति तर्हि तत्र गकारपञ्चकं नूनं स्मर्तव्यम्
गौ गंगा गौ गायत्री मंत्रम गीता अपि च गुरु परंपरा एतत् पंच तत्त्वम् अस्ति भारतस्य अभिज्ञानार्थम् तद्वत् मकारत्रयम् मैथमेटिक्स म्यूजिक मीटर इति त्रयम् स्मृत्य संस्कृत भाषा विषये विचारणीयम् परं मानकं सरलं भवेत् इत्येतदर्थम् यथा भवद्भिः उक्तं कक्षासु विद्वत् जनाः प्राचार्याः अध्यापकाः शिक्षकाः सरल संस्कृत माध्यमेन पाठयन्ति चेत् संस्कृतं पाठयन्तु वा इतिहासं वा भूगोलं वा सामाजिकशास्त्रं वा यत्किमपि पाठयन्तु तत् कर्तुं शक्यते आङ्ग्लभाषामपि भवान् संस्कृतमाध्यमेन पाठयितुं शक्नुवन्ति यतोहि अनेके आङ्ग्लजनाः संस्कृतभाषां शिक्षितवन्तः अवगतवन्तः काश्चां पठितवन्तः परं तदर्थं यथा हिन्दीभाषायाम् औच्चे नियत् चाहिये तत्र समर्पणम् अपेक्षते डेडिकेशन् अपेक्षते आस्था परं ततः परमपि प्रशासनस्य अपि अभिरुचिः स्यात् तत्र प्रधानमन्त्रीमहोदयस्य स्मरणम् अत्र भवता आचार्येण कृतं ते इच्छन्ति यत् अन्तिमजनं यावत् संस्कृतं प्राप्तं स्यात् इति तदर्थं वयं सर्वे उत्तरदायिनः वयं सर्वे यदि वयं दैनन्दिने संस्कृतस्य प्रयोगं कुर्मश्चेत् सरलं भवति अपि च ये जनाः शृण्वन्ति तेपि उत्साहिताः भवन्ति स्मृत्वा स्मृत्वा तेषामपि संस्कारभावः जागर्ति इति मन्ये अत एव संस्कृतभारत्या यदारब्धम् आरम्भे अनेकैः उपहासः क्रियते स्म यतोहि तत्र अनेकाः व्याकरणसम्बद्धाः त्रुटयः भवन्ति स्म परं शनैः शनैः तेषाम् अमुना अभियानेन यत् संस्कृतं भाषितं स्यात् सामान्यजनाः अपि वक्तुम् अर्हेयुः इति कृत्वा यत्किमपि प्रयतितं या काचिदपि प्रक्रिया ते अवलम्बिता तेन शनैः शनैः प्रायेण तेषामपि चत्वारिंशत् वर्षाणि जातानि इति मन्ये यतोहि 82 वर्षे अहं जानामि तस्मिन् समये बेङ्गलूरुनगरे एका अन्ताराष्ट्रियगोष्ठी आसीत् कम्प्यूटर् विज्ञानं संस्कृतं च इति तत्र संस्कृतभारती इति हिन्दूसेवाप्रतिष्ठाने नाम्ना कार्यं करोति स्म अनन्तरं संस्कृतभारती जाता दिल्ल्यां ते सर्वे स्वयं सेविना आगता ते एतत् अभियानम् आरब्धं परं अनेन अभियानेन जनेषु एषा दृढा मतिः प्रतिष्ठिता जाता यत् सामान्यजनाः अपि वक्तुं शक्नुवन्ति सरलं मानकं संस्कृतमिति साम्प्रतं 5 वा 7 ग्रामाः सन्ति यत्र संस्कृतं भाष्यते तर्हि तदर्थं प्रयासः केन प्रकारेण सञ्चारमाध्यमानि इति सन्ति आकाशवाणी दूरदर्शनं साम्प्रतं तु इन्फार्मेशन् टेक्नोलजि सूचना प्रौद्योगिकी सूचना प्राविधिकी एतावती समृद्धा जाता यत् तत्र अनेके युवानः युवत्याः अहं पश्यामि तेषां यूट्यूब् चेनल् अस्ति संस्कृतमाध्यमेन ते संस्कृतवार्ताः स्थापयन्ति अनेकाः त्रुटयः सन्ति भवन्तु नाम व्याकरणसम्बद्धाः अतीव मानकत्वं तत्र नास्ति परम् आरम्भः क्रियते चेत् अनन्तरं मानकत्वम् अपि आगमिष्यति एषा लिबर्टी स्वीकर्तव्या अस्ति संस्कृतज्ञैः संस्कृतविद्वद्भिः अन्यथा किं भविष्यति या स्थितिः अस्ति सा एव स्थास्यति मानकं सरलं संस्कृतम् अस्माभिः सर्वैः अङ्गीक्रियते व्यवहारे आदीयते तर्हि सहजरीत्या वयं गृहेपि बालैः सह ये गृहसदस्याः तैः सह संस्कृतभाषा वक्तुं शक्नुमः सङ्कोचः अपगमिष्यति सङ्कोचः कीदृशः यत् तत्र अनेकानि स्खलनानि भविष्यन्ति वा अनेकाः व्याकरणसम्बद्धाः त्रुटयः भवन्ति यत् मेथमेटिकल् गणितात्मकी एषा अभिव्यक्तिः अस्ति इति कृत्वा अभ्यासः अपेक्षते अभ्यासेन सर्वं सेत्स्यति इति अहं जानामि अधिकं किं वच्मि एतत् 5 निमेषपर्यन्तम् अहं वदामि भवन्तः जानन्ति परं स्थितयः साम्प्रतं परिवर्तिताः सन्ति भाषाविषये सर्वभारतीयभाषासमितिया सर्वासां भाषाणां विषये कार्यं करोति तद्विषये आयोगः शब्दावली आयोगः अपि कार्यं करोति परं मूलत्वेन संस्कृतम् आधृत्य
विविधाः भारतीयाः भाषा अपि जहामहोदयेन वैदेशिक्यः भाषा अपि अत्र उक्ताः। यतो मया किञ्चित् मैक्स मुलर भवन्तः डॉयच् जर्मन भाषाया अध्ययनं कृतं, सर्टिफिकेट कोर्स प्रमाणपत्रीय अध्ययनं, तत्र तेषां संख्या गणनं वर्तते एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश इति। तेषां जर्मन भाषायां आइन स्वाई द्राई फियर फ्यूम्प जैक्स जीबन ऑक्ट नाइन से ऑक्ट अष्ट फ्यूम्प पंच द्राई द्वि तत्र ध्वनि साम्यम अस्ति। अपि च यथा अस्माभिः विभक्ति सहिताः शब्दाः प्रयुज्यन्ते, यथा अस्माभिः कंपाउंड वर्ड्स समस्त शब्दाः प्रयुज्यन्ते, तद्वत् डॉयच भाषायां जर्मन भाषायां संयुक्त वाक्यं बृहद् वाक्यं भवति। यथा कादंबरी काव्य अस्ति गद्य काव्य, तद्वत् एनां भाषां जानामि इति कृत्वा अहं वदामि, परं विश्वसिमि अन्याः अपि भाषाः तत्र प्रभावः। एतदर्थम् अहं सरलरीत्या एकम् उदाहरणम् अहं स्थापयामि। कबीर साहब तेषां दोहा अस्ति, चलती चाकी देख के दिया कबीरा रोय, चलती चाकी देख के दिया कबीरा रोय, दो पाटन के बीच में साबित बचा न कोई। भवन्तः सर्वे जानन्ति अत्र संस्कृतम् अस्ति। यतो हि ये जना येषां मातृभाषा मैथिली भवतु, ब्रज भवतु वा बंगाली भवतु वा उड़िया भवतु, ते यदि स्वीय भाषायाः विषये अनुसंधानं कुर्वन्ति चेत् एतत् तत्त्वम् अवगतं भविष्यति। चलति चलति चलधातु, चलति चलतः चलन्ति, चलति चाकी चक्रम, चलति चाकी देखकर दृष्ट्वा, चलति चाकी देखकर दिया दत्तम, कबीरा इति नाम रोय रोदनम संस्कृतम अस्ति। दो पाटन के बीच, द्वे पाटन पट्ट पट्टे एवं दो पाटन के बीच में, बीच में इति देशज शब्द है, साबित सुरक्षित है, बचा अवशिष्ट है, न कोई न कोपि संस्कृतम अस्ति। तद्वत् काठियावाड़ी मम मातृभाषा अस्ति, तत्र दोहा इति उच्यते, भवन्तः जानन्ति गरबा सामूहिक नृत्यं भवति गुजरात राज्ये, दोहा भवति गायनं, दोहानां छन्दसां दोहानां गायनं भवति दोहा इति। तळपति शब्द, तळपति शब्द इति ये कृषकाः श्रमिकाः ग्राम्याः जनाः ग्रामीणाः जनाः सन्ति तेपि तेषां शब्दानां प्रयोगं कुर्वन्ति, तेषु शब्देषु अयं दोहा अस्ति। परम् अत्र संस्कृतम् अस्ति 90% आचार्य। आभना थांभला रोज उभा रहे, वायुनो वींजनो रोज हाले, आभना थांभला रोज उभा रहे, वायुनो वींजनो रोज हाले, उदयने अस्थना दोरड़ा पर रविराज महाले, पछी भागती भागती पड़ी जती रात नव सूर्य ने हाथ आवे, ए कर्मवादी बधा कर्म करता रहे, एहने ऊंघवु केम फावे, एहने ऊंघवु केम फावे। अत्र सर्वेपि आचार्य शब्दा सन्ति तलपति शब्दा ग्राम्य शब्दा। आभ आकाशः, आकाशादेव आभ संजातम्, थांबला स्तंभ थंभ थांबलो, आकाश स्तंभ थांबला, रोज प्रतिदिनम उर्दू भाषाया प्रभाव फारसी भाषाया प्रभाव, उभार है उत्तंबनम ते तिष्ठन्ति उत्तिष्ठन्ति, आभना थांबला रोज उभार है, वायु वायु शब्द संस्कृत शब्द है, व्यंजनो व्यजनम व्यजनम वायु का व्यंजन चलता रहता है, वायुनो रे व्यंजनो रोज हाले हलति हलता हलन्ति सर धातु अस्ति तत्र हलति हाले चलति, उदय ने अस्त, उदय अस्त संस्कृत शब्द है, दोरुरु इति अगेन फारसी भाषाया,
उदयने अस्तनादो रविराज सूर्य संस्कृत शब्द है। पक्षी पश्चात भागती भागती भज्यमाना भज्यमाना पड़ीजती पड़ीजती पतंती पतंती रात रात्रि सूर्य ने सूर्य संस्कृत शब्द न आवे न आगच्छति। ये कर्मवादी बधा कर्म करता ते सर्वे कर्मवादी न कर्म कुर्वन्ती ये हने उंघवो एतेषां कृते शयनम उंघ इति कोलोक्वियल शब्द देशज शब्द भावे स्फुरति वा धातु प्रयुज्यते। अतएव वक्तुं शक्यते सर्वाः अपि भारतीया भाषा प्रादेशिक्यः भारतीयाः भाषा तत्र प्रतिशतं सप्तति पंचसप्तति अशीति वा प्रतिशतमिताः शब्दाः संस्कृत भाषायाः सन्तीति सिद्ध्यति। अतएव येषां येषां मातृभाषा भिन्ना अस्ति तेपि स्वीय मातृभाषाया आधारेण अपि अनुसंधानं कर्तुं शक्नुवन्ति यत् केन प्रकारेण अस्याः देववाण्याः दिव्यवाण्याः प्रभावः तत्र अस्ति इति। व्याकरण प्रभावः शब्दनि प्रभावः अपि च अभिव्यक्ति प्रभावस्तु अस्त्येव। अपरम् एकं तत्त्वम् अहमत्र उद्घाटयामि। आदिशंकरस्य भगवान भाष्यकारस्य समयः सप्तमशताब्दीयः इति विद्वांसः आमनन्ति। केचन किञ्चित् तत्र मतभिन्नम् अस्ति। अत एव साम्प्रतं चतुर्दशशतवर्षाणि एवम् आहत्य त्रयोदशशत वा चतुर्दशशतवर्षाणि भगवतः भाष्यकारस्य आचार्यशङ्करस्य मातृभाषा का आसीत् भवन्तः जानन्ति? भगवतः भाष्यकारस्य आदिशङ्करस्य मातृभाषा मलयालम्। मलयालम् कालडिग्रामे केरलराज्ये कालडिग्रामे ते प्राप्तजन्मानः पूर्णानद्याः तटे तत्र साम्प्रतमपि गच्छन्तु तत्र तेषां जन्मगृहमपि अपि च वेलियानाड् अस्ति यत्र चिन्मय विश्वविद्यालयः तत्र मातुलस्य मातुः पितुः गृहं तत्र वेलियानाड् इति चिन्मयस्वामीमहोदयेन तत्र आरक्षितमस्ति। अस्माभिः तु अनेकवारं तत्र दर्शनं कृतं मातुः कृतं। यतोहि भारतीया एषा परम्परा यदा पुत्र्याः प्रथमा प्रसूति भवति सा पितृगृहं प्रेष्यते इति एषा परम्परा। अतीव आर्याम्बाः भगवान् शङ्कराचार्यस्य माता सा कालडीतः वेलियानाड् इति एर्नाकुलं जनपदः वर्तते तत्र प्रेषिता पितुः गृहे। तत्र भगवान् भाष्यकारस्य जन्म तत् कक्षा साम्प्रतमपि आरक्षितः अस्ति चिन्मय विश्वविद्यालयेन चिन्मय आश्रमेण। तैः यत्किमपि रचितं विरचितं भाषितं भाष्यकृतं सर्वं संस्कृतभाषायां कृतं कथं प्रश्नः अयं। न केवलम् आदिशङ्करेण आचार्येण ये अन्ये आचार्याः सन्ति रामानुजाचार्यमहोदयाः वल्लभाचार्यमहोदयाः मध्वाचार्या तैः सर्वमपि स्वीयमातृभाषां विहाय संस्कृतभाषायां साहित्यं कथम् उपनिबद्धम् इति प्रश्नः। यतोहि सार्धैकसहस्रवर्षपूर्वं भारते संस्कृतम् एव एका राष्ट्रिया भाषा आसीत् सर्वेषां कृते। दाक्षिणात्यः जनाः यदा कश्मीरं कश्मीरान् देशान् गच्छति तदा संस्कृतमाश्रित्य वदति जनाः अपि शृण्वन्ति भाषन्ते च। सामान्यजनाः देशजभाषां मातृभाषां बोली इति भाषां व्यवहरन्ति। परं ये समाजस्य शिक्षिताः वा ये शिष्टाः जनाः सन्ति तेषां कृते तु संस्कृतमेव। अतेव प्रमोदमहोदय कविना वल्लादेन उक्तं काव्यं करोमि नहि चारुतरं करोमि यत्नात् करोमि यदि चारुतरं। यदि किन्नाम ग्रन्थः वल्लादमहोदयस्य भोजप्रबन्धः इति ग्रन्थं नूनं भवन्तः सर्वे पठन्तु ये छात्राः सन्ति तेषां कृते भोजप्रबन्धः। तत्र राज्ञा भोजेन यद्यपि गल्पकाव्यमस्ति परं तत्रापि किञ्चित् याथार्थ्यमस्त्येव। यदि साम्प्रतम् एकविंशशताब्दस्य तृतीये दशाब्दे भारते एतादृशाः सप्त वा दशग्रामाः सन्ति यत्र सर्वेपि संस्कृतं प्रयोक्तुं शक्नुवन्ति तर्हि कथं न तस्मिन् काले एतत् सम्भवम् अस्ति इति वयं मन्यामहे। अत एव अस्माभिः सुनिश्चिततया वक्तुं शक्यते यत्
आचार्यै यत् चिन्तितं यत् भावितं परिभावितं यत् संस्कृतमाध्यमेन वयं कार्यं कुर्मश्चेत् आभारतं सर्वं प्रसरितं प्रचारितं च भविष्यति इति। तादृशं सूचना प्रौद्योगिक तत्वं नासीत् तस्मिन् समये। अतएव एतत् सिद्ध्यति यत् संस्कृतमाध्यमेन अस्माभिः यत् किमपि कर्तुं शक्यते विचार्यते वा तत् सरलतया कर्तुं शक्यते, परं मध्ये किञ्चित् तादृशः दुर्दैवविपाकः सञ्जातः यत् अस्माकीनाः आर्याः वैदिक्यः परम्पराः विलुप्ताः वा विलुप्तिः कृता वा। अतीव अस्माभिः साम्प्रतम् एतदर्थं प्रयच्यते मानकं सरलं संस्कृतं स्यात्। तदर्थम् अस्माभिः नूनम् अभ्यासः करणीयः। साम्प्रतं सौविध्यमपि अस्ति, साम्प्रतं शिक्षानीतौ एतादृक् परिवर्तनमपि कृतमस्ति। अहं भवन्तः जानन्ति, अत्र भवत्या उक्तं वा न, मन् की बात् इति अनुवादकार्यं करोमि विगतेभ्यः अष्टवर्षेभ्यः। तत्र प्रत्येकमपि उपाख्याने एपिसोड् उपाख्याने माननीयः प्रधानमन्त्री नूनं कञ्चित् वैदिकमन्त्रं, किञ्चित् संस्कृतसुभाषितं, कञ्चित् वा क्षेत्रीयभाषा, काञ्चित् वा क्षेत्रीयभाषा कवितां तत्र तस्याः प्रयोगं करोति। यतोहि एतत् समीहितं, यदि उच्चशिखरात् प्रयोगः क्रियते सामान्यजनाः अपि कर्तुं न सङ्कोचम् अनुभवन्ति इति कृत्वा। केवलं विषयोऽयं राजनीतिकः, पूर्वतनप्रशासनेन कियत् कृतम् इति विश्लेषणं न करोमि, यत् तैरपि कृतं, परं तैः तावत् न कृतं यद् अपेक्षितमासीत्। अत एव साम्प्रतं प्रशासनं तु करोत्येव करिष्यत्येव, परम् अस्माकं व्यक्तिशः प्रतिजनम् अस्माभिः करणीयम् इति दायित्वं छात्रैः आचार्यैः शिक्षकैः सर्वैः स्वीकरणीयमस्ति। अत एव कक्षासु यदा माध्यमं भवति पाठनस्य, तत् माध्यमं भवतु, माध्यमं पुल्लिङ्गः नपुंसकलिङ्ग उभयलिङ्ग, यतोहि गणितात्मिका एषा भाषा, अत एव जनाः विशङ्कन्ते, परं सा भीतिः अपगता भविष्यति प्रयोगेण। अयं मम अनुभवः, अतीव सविश्वासं स गौरवं कथयामि, भवन्तः प्रयोगं कुर्वन्तु गृहे वा मित्रैः सह वा अन्य सतीर्थैः सह वा, गुरुजनाः अपि अध्यापयन्तु भवतु, नाम संस्कृतस्य प्रयोगः भवतु, मध्ये आङ्ग्लभाषायाः हिन्दीभाषायाः प्रयोगः मातृभाषायाः प्रयोगः अपि भवतु। वयम् अनुदाराः नैव, यतोहि सर्वाः भाषाः मातुः सरस्वत्याः स्वरूपत्वेन वयं स्वीकुर्मः। परं यदि सरलं मानकं संस्कृतं प्रतिष्ठापितं कर्तव्यमस्ति चेत् तर्हि अस्माभिः कटिबद्धैः भाव्यम् एतदर्थं। शिक्षाप्रणाल्याम् एतद् यत् परिवर्तनं क्रियते, पाठ्यपुस्तकानां निर्माणमपि कृत्य अहं सहजं कथयन् आसम्, यत् पुस्तकद्वयं मया अनूदितमस्ति, एकं गुजरातीभाषातः संस्कृतभाषायां, तत् विगते वर्षे साहित्य अकादम्या भवता दृष्टं, तत् प्रकाशितं, प्रोफेसर भोलाभाई पटेल इति गुजरातीभाषायाः विद्वान् साम्प्रतं तु दिवङ्गतः, तेन देवोनी घाटी इति लिखितं, तत्र संस्मरणानि सन्ति भोलाभाई पटेल महोदयस्य। तस्य अनुवादकार्यं यदा राधावल्लभ त्रिपाठी महोदयाः तत्र संयोजकाः आसन् केन्द्रीयसाहित्य अकादम्यां, तैः उक्तं यद् भवान् गुजरातीभाषां जानाति, संस्कृतभाषायाम् अनुवादं करोति, तत् कृतं, तत् प्रकाशितम्। अपि च असमप्रशासनेन लाचित् बर्फुकन्, वीरहृदयः लाचित् बर्फुकन्, बर्फुकं तत्रत्यः वीरः, यथा अस्माभिः शिवाजी छत्रपति शिवाजी महाराणा प्रताप आद्रियते येन विधिना, तद्वत् लाचित् बर्फुकन् तत्र असम नार्थ् ईस्ट् क्षेत्रे, तद्विषये आङ्ग्लभाषायाम् आसीत् अरूपकुमार महोदयस्य पुस्तकं, तत् पुस्तकं संस्कृतभाषायां सरलसंस्कृतभाषया मया अनूदितमस्ति, पुस्तकद्वयं मम सौभाग्यं, संस्कृतविद्यायाः अनुग्रहः इति आमिनोमि। अत एव भवन्तः युवानः छात्रा शोधच्छात्रा वा, आचार्याः अध्यापकाः तु सन्त्येव, ते तु प्रतिबद्धाः,
परं छात्राः यदि इच्छन्ति चेत् केन प्रकारेण अस्माभिः संस्कृतस्य भाषितप्रयोगः वा लेखनप्रयोगः कर्तव्यः इति चिन्त्यते चेत् यत्किमपि दैनन्दिनी लिख्यते वा डायरी लिखते हैं रात्रौ दश वा पञ्च वा पञ्चदश वा वाक्यानि लिखन्तु संस्कृतभाषया तत्र भवन्तु नाम त्रुटयः न कापि बाधा अनन्तरं परिष्कारः भविष्यति वरिष्ठः छात्रः वा गुरुजनः अस्ति तत्र तस्य साहाय्येन परिष्कारः कर्तव्यः स्वतः अपि परिष्कार अभ्यासेन परिष्कारः भविष्यति अहं तु एतदपि अत्र संयोजयामि भगवन् यत् यथा सचिन तेन्दुलकरः अस्ति विराट कोहली अस्ति ते सर्वे विश्वविख्याताः क्रिकेट क्रीडकाः परम् एकस्मिन् दिने नैव सञ्जाता तैरपि प्रथम विथ्यां गृहपार्श्वे स्वीय ग्रामे अनन्तरं जनपदे क्रीडितम् अनन्तरम् अन्ताराष्ट्रियख्यातिः वाप्ता अस्ति अत एव अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते तत्तु सिद्धं वाक्यम् अस्माकं वेदमन्त्रः तु तत्र टेक्निकल् डिफिकल्टि अस्ति अहमपि न जानामि वेदमन्त्राणाम् अनुवादकार्यं किञ्चित् मम कृतेपि तत्र काठिन्यं वर्तते परं लौकिकं संस्कृतम् अस्ति पुराणग्रन्थाः वा महाभारतं वा श्रीमद्भगवद्गीता भाषां पश्यतु तत्र अतीतरां सारल्यमस्ति अतीव सरलं मानकं संस्कृतम् अस्माभिः स्वीकर्तव्यमस्ति अस्य समयस्य एतत् द आवर ऑफ द टाइम ऐसा कुछ बोलते ना अंग्रेजी में idiom है कि ये कॉल ऑफ द दिस टाइम मतलब ये समाह्वानम है हमारे सामने कि हमें स्वीकार करना होगा अस्माभि नूनम स्वीकर्तव्यम अन्यथा आगामिनी संतति ही कथयिष्यति या अस्माकं पूर्वजैः न कृतमिति अतएव सरलम मानकम संस्कृतम आदर्शभूतम अस्ति सर्वभाषा समिति तदर्थम सर्वात्मना प्रयतते तद् अभिनन्दनीयम् अस्माभिः सर्वे अपि च अस्माभिः प्रयोगं कृत्वा एतदर्थं सततम् अभ्यासः करणीयः किम् अधिकं वदामि एतदुक्त्वा विररामि धन्यवादाः जयतु भारतम् जयतु भारतम्।